दगादने कञ्चक्षुर्मृतस्य पानुनस्याग्नेः अपराध्या वा पृथिवी अन्तरिक्षकुं सूर्य आत्मा जगतस्य सुभस्य आन इडा पृथिवीरदे सुस्मित्स्वा नरः सविता देव एतु अभियता जुवानो मत्सदानो कृष्वर् जगदाभि पृथिवे ಮಾನವ ಚಂದ ಮುದ ಮಾನವ ಚಿತ್ತ ಮಾನವ ಪದೇ
Yeah.
सेनाय च नमो कुन्द्याय च अनन्याय च नमो कृष्णवेदप्रवेशाय च नमो निधङ्गिरे च बुद्धिमते च नमस्ते क्षेत्रवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः सुयाय च भ्याय च नमः कर्याय च निव्याय च नमः कुल्याय च सस्याय च नमो नादेयाय च नमः कुभ्याय च भ्याय च नमो विद्याय च तव्याय च नमो विद्याय च विद्याय च नमो भ्याय च भ्याय च नमो भाद्याय च रेद्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च रुणाय च नमः सङ्गमे च पशुपतये च नमो उराय च भीमाय च नमो रेवताय च दूरेवताय च नमो हन्ते च हनीयसे च नमो ऋषेभ्यो हरिकेशेभ्यो नमस्काराय नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च नमः पार्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तेभ्याय च गुल्याय च नमः सत्याय च वेण्याय च नमः शिव्याय च भाषाय च नमः कृपंशिलाय च क्षयराय च नमः कपतिरे च पुरस्ताय च नम हिरण्याय च प्रभ्याय च नमो ज्ञाय च नमस्तल्याय च गेज्याय च नमो हृद्याय च निवेद्याय च नमः काश्याय च गुमरेष्ठाय च नमः